नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्पेन उक्तं यत् सः ईरान देशस्य विरुद्धं सैन्यकार्याचरणान् समापयितुं विचारयति। ट्रूथ सोशल इत्यत्र एकस्मिन् लेखे ट्रम्पः अवदत् यत् ते सैन्यकार्याचरणे स्वलक्ष्यं साधयितुम् अतीव समीपे सन्ति। अतः मध्यपूर्वदेशे सैन्यप्रयासानां परिसमाप्तिं कर्तुं चिन्तयन्ति। तस्य सन्देशः अधुना पर्यन्तं प्रबलतमं सङ्केतम् आसीत् यत् सः फेब्रुवरी 28 दिनाङ्कात् आरब्धा शत्रुता शीघ्रमेव समापयितुं सज्जः स्यात्। फेब्रुवरी मासस्य 28 दिनाङ्के अमेरिका इस्राएल देशयोः आक्रमणानां प्रतिक्रियारूपेण ईरान देशस्य तीव्र आक्रमणावधौ ट्रम्पस्य इदं वक्तव्यम् आगतम्। संयुक्त राज्य अमेरिकया सम्प्रति समुद्रे विलम्बितस्य ईरानस्य तैलस्य विक्रयणाय अनुमतिः प्रदत्ता। 30 दिनेभ्यः प्रतिबन्धात् मुक्तेः घोषणा अपि कृता। अमेरिका देशस्य वित्त सचिवः स्कॉट बेसेंट इत्येषः अवदत् यत् अस्य निर्णयस्य उद्देश्यम् अस्ति यत् पूर्वमेव उपलभ्यमानानां तैलपूर्तिं मुक्तं कृत्वा वैश्विकापणं शीघ्रमेव स्थिरं करणीयम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना ह्यः ईरान देशस्य राष्ट्रपतिना डॉक्टर मसूद पेजेशकियन इत्येन सह वार्तालापं कृत्वा ईद नौरोज पर्वयोः च शुभाशयाः प्रदत्तवान्। अयम् उत्सवकालः पश्चिमेष्यायां शान्तिं, स्थिरतां, समृद्धिं च आनयति इति उभौ नेतारौ आशां प्रकटितवन्तौ। सामाजिक अन्तर्जालीय सन्देशे प्रधानमन्त्री श्री मोदी अस्मिन् क्षेत्रे महत्वपूर्ण मूलसौकर्याणाम् उपरि आक्रमणस्य निन्दाम् अकरोत्, येन वैश्विक आपूर्ति शृङ्खलाः च बाधिताः भवन्ति। ईरान देशे भारतीय नागरिकाणां सुरक्षायै ईरान देशस्य निरन्तर समर्थनस्य श्री मोदी प्रशंसाम् अकरोत्। उत्तर प्रदेशस्य प्रवासस्य तृतीये तथा अन्तिमे दिने राष्ट्रपतिः द्रौपदी मुर्मुः ह्यः मथुरा जनपदस्य गोवर्धने दानघाटी देवालयं गत्वा प्रार्थनां कृतवती। देहलीं प्रत्यागमनात् पूर्वं राष्ट्रपतिः पारम्परिकं गोवर्धनं प्रदक्षिणामपि अकरोत्। अवधेयं यत् राष्ट्रपति पदासीनया मुर्मुः वर्यया स्वीया उत्तर प्रदेशस्य 3 दिवसीया यात्रा गुरुवासरे अयोध्यायां श्रीराम जन्मभूमि मन्दिरस्य दर्शनेन सह आरब्धा। ततः परं सा इस्कॉन मन्दिरे, वृन्दावने, प्रेम मन्दिरे च पूजार्चनां कृतवती। ह्यः देशस्य विभिन्नेषु भागेषु ईद उल फितर उत्सवः आचर्यत। अयम् उत्सवः रमजान इत्यस्य उपवासमासस्य परिसमाप्तिम् असूचयत्। केन्द्रीय रक्षामन्त्री राजनाथ सिंहः अवदत् यत् विश्वं सङ्कटकाले अस्ति, यत्र अनेकेषु देशेषु संघर्षाः प्रचलन्ति। सः अवदत् यत् पश्चिमेष्यायां प्रचलिताः आक्रमणानां न केवलं भारतस्य अपितु सम्पूर्णस्य विश्वस्य कृते चिन्तायाः विषयाः सन्ति। पश्चिमेष्या देशे वर्तमान संघर्षात् उद्भूतस्य ऊर्जा खाद्य संकटकालस्य विषये सः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे देशः एतादृशात् सङ्कटात् सुरक्षितः अस्ति। सः उत्तराखण्ड राज्यस्य हल्द्वारी नगरे राज्य सर्वकारस्य चतुर्षाणां पूर्त्यवसरे आयोजिते कार्यक्रमे सम्बोधयन् आसीत्। केन्द्रीय पर्यावरण वन्य ऋतु दशां परिवर्तन मन्त्री भूपेन्द्र यादवः देशस्य विकासाय, अर्थव्यवस्थायाः, पर्यावरणस्य च मध्ये सन्तुलित दृष्टिकोणस्य आवश्यकतायाः विषये अवधानं प्रदत्तवान्। अन्तर्राष्ट्रीय वन दिवसस्य अवसरे ह्यः देहरादून नगरे 2 दिवसीय राष्ट्रीय कार्यशालायाः उद्घाटनसत्रं सम्बोधयन् सः वदत् यत् एतत् सन्तुलनं प्राप्तुं विज्ञान आधारित दृष्टिकोणस्य आवश्यकता वर्तते।
भारतस्य निर्वाचन आयोगेन ECI इत्यनेन राज्ये विशेषगहनसंशोधनस्य SIR अभ्यासस्य अंशरूपेण मतदातृसूच्यां मतदातॄणां समावेशनम् अथवा बहिष्करणम् इत्येतैः सम्बद्धाः याचिकाः श्रोतुं पश्चिम बंगाल राज्ये 49 याचिकाः न्यायाधिकरणानि निर्मितानि। भाजपेति दलेन केरलं राज्यस्य आगामी विधानसभा निर्वाचनाय 11 प्रत्याशिनां तृतीया सूची प्रसारिता। भारत ऋतुविभागेन IMD इत्यनेन ह्यः ओडिशा पश्चिमबंग देशयोः सिक्किम प्रदेशे च ओलावृष्ट्या सह मेघगर्जनस्य कृते नारङ्गवर्णीया सञ्चेतना प्रदत्तास्ति। अद्य पर्यन्तं छत्तीसगढ़ राज्ये कर्णाटके आन्ध्रप्रदेशे च मेघवृष्टेः विद्युत्स्खलनस्य च पूर्वानुमानम् अपि विभागेन कृतम्। अग्रिमेषु दिनेषु पूर्वोत्तरराज्येषु अपि एतादृशेः स्थितेः अपेक्षा अस्ति। एतदतिरिच्य केरलं माहे प्रदेशयोः अद्य उष्ण आर्द्र ऋतोः सम्भावना विद्यते इति वार्ताः। धन्यवादाः।